व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके ऋषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य प्रथमपादस्य विचारः चलति। पूर्वदिने संख्यायाः अतिशदन्तायाः कनु इति सूत्रं यावत् व्याख्यानं जातं तत्र प्रतिपादितं यत् अतिशदन्तायाः कन् इत्यत्र अति इत्यनेन अत्र कति इत्यस्य प्रतिषेधः न भवति इति भूयान् विचारः तत्र जातः। ति प्रतिषेधात् डति ग्रहणमिति चेत् अर्थवत् ग्रहणात् सिद्धम्। अर्थात् तत्र अतिशदन्तायाः कन् इत्यत्र डतेश्य इत्यविवक्तव्यम् आसीत्। कतिभिः क्रीतं कतिकम् इत्यादिषु स्थलेषु तत्र यतो हि अत्र कति शब्दात् कन् प्रत्ययः न स्यात् तत्र त्यन्तायाः शदन्तायाः संख्यायाः निषेधात् इति अत्र विचारः जातः। तत्र कथितं डति इत्यत्र यः ति वर्तते सः अत्र अनर्थकः वर्तते। 20 इत्यत्र यः ति वर्तते, 80 इत्यत्र यः ति वर्तते, 70 इत्यत्र ति वर्तते, 90 इत्यत्र यः ति वर्तते स अर्थवान् वर्तते। अतः तत्र तेषां निषेधः। किन्तु डति इत्यत्र ति अर्थवान् नास्ति इति कृत्वा तस्य निषेधस्य आवश्यकता एव नास्ति। अर्थवत् ग्रहणात् सिद्धम् इति वार्तिकेन तथा प्रतिपादितमासीत्। यद्यपि एतद्विषये भाष्यकारः विचारितवान् यत् कस्यचित् कथनमेवं वर्तते यत्र अर्थवत् परिभाषा अत्र न प्रवर्तते, तत्रापि अत्र एवं भूतः विचारः जातः। अत्र केवलेन प्रत्ययेन अर्थः न गम्यते, अपि तु प्रकृतिप्रत्ययान्ताभ्याम् अर्थस्य ज्ञानं भवति। भाष्यकारः अत्र केवलस्य प्रत्ययस्य अर्थाभिधानं स्वीकृतवान्। सः कथ्यते केवलेनापि प्रत्ययेन अर्थः गम्यते। कथम् उक्तम्? अन्वय व्यतिरेकाभ्याम्। तस्मिन् प्रत्यये सति सः अर्थः प्रतीयते, अभावे सः अर्थः न प्रतीयते इति कृत्वा तस्मिन् अर्थे बोधकत्वेन स एव प्रत्ययः तत्र शक्तः भवति इति कृत्वा प्रत्ययस्यापि अर्थवत्ता स्वीक्रियते इति तात्पर्यं वर्तते। एतद्विषये कैयटः प्रतिपादितवान् शास्त्रव्यवस्था हेतुः अन्य व्यतिरेक गम्य अर्थवत्ता आश्रियते। अतएव शे अर्थवत् ग्रहणात् आकाशे कुशे यत्र शे शब्दस्य ग्रहणं न भवति, शे इत्यनेन शे प्रत्ययस्य ग्रहणं भवति। उपसर्गाणामपि केवलानां प्रयोगाभावात् लौकिक्या अर्थवत्तायाः अभावात् अन्य व्यतिरेक व्यवस्थापि एषा आश्रियते तेषां विषये भी। तो एवं रीत्या
तत्र व्यवस्था भवति। नागेशभट्टोपि अत्र कथितवान् शास्त्रवासना परिकल्पित अन्वय व्यतिरेकाभ्यामेव सार्थवत्ता वक्तुं शक्यते। अर्थात शास्त्रे यः अर्थः कथितः यस्मिन् अर्थे सः प्रत्ययः तत्र विहितः सः अर्थः अन्वय व्यतिरेकाभ्यां ज्ञायते, किन्तु लौकिकः अर्थः न वर्तते। यतो हि लोके केवलेन प्रत्ययेन केवलया प्रकृत्या अर्थः न गम्यते, प्रकृति प्रत्ययाभ्यामेव सः अर्थः गम्यते इति तत्र लोके व्यवहारः भवति। तो अत्र भाष्यकारेण या व्यवस्था अत्र कथिता वर्तते केवलापि प्रत्ययेन अर्थः गम्यते कथम उक्तं न व्यतिरेकाभ्याम्। अन्यथा सर्वत्र केवलेन प्रत्ययेन अर्थः गम्यते इति स्वीक्रियते। तर्हि भाष्यकारस्य पूर्वं कथनं वर्तते नापि केवलः प्रत्ययः नापि केवला प्रकृतिः इति भाष्यकारस्य कथनं वर्तते तत्कथनात् विरोधस्य। अस्मात् हेतु तस्य कैयटेन या व्यवस्था कृता वर्तते शास्त्र व्यवस्था हेतु अन्य व्यतिरेक गम्य अर्थवत्ता आश्रियते। शास्त्र व्यवस्था हेतु अर्थात यस्मिन् अर्थे सह प्रत्ययः विहितः सह अर्थान्वय व्यतिरेकाभ्यां केवलेन प्रत्ययेन सह शास्त्रीय अर्थः गम्यते, लौकिकः अर्थः न गम्यते इति तस्य तात्पर्यं। तस्यैव अनुमोदनमत्र कृतवान् नागेशभट्टोपि शास्त्रवासना परिकल्पित अन्वय व्यतिरेकाभ्यां तत्र केवलेन प्रत्ययेन अर्थः गम्यते, भिन्नार्थः कश्चन न गम्यते एतस्य तात्पर्यम् आयाति। तेन पूर्वभाष्य कथनस्य विरोधः अपि न जायते अनया रीत्या ज्ञातव्यं वर्तते। अन्यथा तत्र भाष्यग्रन्थद्वय मध्ये विरोधः स्यात्। तो एवं विचारः पूर्वदिने कृतः आसीत्। अधुना केवलं तस्य विषये अत्र पूर्वानुमोदनमेव अस्माभिः विहितं वर्तते। अग्रे सूत्रं वर्तते वतो रिड्वा इति, यस्य विषये अद्य विचारः भवति। वतो रिड्वा इति सूत्रं यद् वर्तते तस्य विषये पूर्वं काशिकाकारः किं वदति पूर्वं वयं विचारयामः। काशिकाकारः कथयति अत्र वत्वन्तस्य संख्यात्वात् कन सिद्ध एव तस्य तु अनेन वा इडागमः विधीयते। अर्थात वत्वन्तः यः वर्तते यदा अत्र वत्वन्तः वर्तते अत्र एतावान् तावान् यावान् एते शब्दाः अत्र वतु प्रत्ययान्ताः वर्तन्ते। तो एवं भूताः एते वतु प्रत्ययान्ताः ये शब्दाः वर्तन्ते संख्यात्वेन अभिमताः। तत्र कन्तु भवत्येव संख्याति शतन्तायाः कनिति सूत्रेण कन सिद्धः वर्तते। अत्र किं क्रियते तो तस्य तु अनेन अर्थात वतु प्रत्ययस्य अनेन विकल्पेन इडागमः विधीयते। अतएव अत्र एतस्य अर्थः भवति वतोः परस्य कनो वा इडागमः भवति आर्हीयेषु अर्थेषु। वतु प्रत्ययात् परः यः कनु प्रत्ययः सः इडागमं लभते आर्हीयेषु अर्थेषु। अर्थात तावतीं संख्याम् अर्हति इति तावतिकः तावत्कः, यावतीं संख्याम् अर्हति इति यावतिकः यावत्कः। एवं रूपेण अत्र यावत् तावत् शब्दात् पूर्वं कन् प्रत्ययः अनन्तरं वतो रिड्वा इति सूत्रेण विकल्पेन इडागमे सति तावतिकः इडागमाभावे तावत्कः एवं यावतिकः यावत्कः एवं रूपेण अत्र विचारः अत्र संजातः। अग्रे तावत् भाष्यकारः एतद्विषये किं वक्ति विचारयामो वयम्। भाष्यकारः कथयति कस्य अयम् इड् विधीयते। अत्र वतोः इड्वा इति लिखितं वर्तते। वतोः इत्यत्र
किमस्ति वतो इति इत्यत्र पंचमी विभक्ति वर्तते। वतः परस्य वतुः परस्य क प्रत्ययस्य इडागमः भवति इति एतस्य सूत्रस्य अर्थः निष्पद्यते। एवं रीत्या वयं विचारयामः। अत्र वतो ऋडवा इति यत् सूत्रं वर्तते सः अत्र प्रतिपादयति यथा पूर्वं यत् वन तत्वात् परस्य कन प्रत्ययस्य वैकल्पिकः इडागमः इति यत् पूर्वम् अस्माभिः उक्तं। तर्हि अत्र स्वतः सिद्धः भवति यत् अयम् इडागमः कप्रत्ययम् उद्देश्य विधीयते न तु वतु प्रत्ययम् उद्देश्य विधीयते। तथापि अत्र प्रश्नः भवति यतो हि अत्र कन् इत्यस्य अत्र ग्रहणं नास्ति। यद्यपि कन् प्रत्ययः संख्याति षदन्तायाः कन् इत्यस्मात् अत्र अनुवर्तते तथापि सूत्रे तस्य अभावात् अयं प्रश्नः स्वाभाविकतया तत्र उत्थितः भवति। कस्य अयम् इड् विधीयते उच्यते कन् इत्येव। तत् कनः ग्रहणं कर्तव्यं चेत् कनः तो वतोः कन् इड् वा वतोः कनिड् वा इति सूत्रं भवितव्यं। कन् प्रत्ययस्य ग्रहणं करणीयं। तत् कनः ग्रहणं कर्तव्यम्। अक्रियमाणे हि प्रत्ययाधिकारात् प्रत्यये अयं विज्ञायते। यतो हि यदा अत्र कनः ग्रहणं न क्रियते तो अत्र प्रत्याधिकारः वर्तते। प्रत्यय इति सूत्रस्य अधिकारः आपञ्चपरिस्वातेरधिकारः वर्तते। तर्हि अत्र वतु इत्यनेन वतु प्रत्ययस्यैव ग्रहणं स्यात्। वतुः इडागमः स्यात् न तु कनः इडागमः स्यात् इति एवं अत्र भवति। अतएव अत्र उक्तं भाष्यकारेण तत् कनः ग्रहणं कर्तव्यं। क्रियमाणे हि प्रत्याधिकारात् प्रत्ययः अयं विज्ञायते। इट् इति प्रत्ययः स्यात् इति एवं रूपेण अत्र स्वरूपं जायते। यतो हि अत्र इट् इति इडागमः क्रियते किन्तु इट् इति प्रत्ययः स्यात् यतो हि प्रत्याधिकारे विहितः अयं तत्र आगमः वर्तते। उच्यते अत्र न भवति। कथमिति चेत् टित्करणसामर्थ्यात् आदिर्भविष्यति। टित्करणसामर्थ्यात् अयम् आदिर्भविष्यति यतो हि आद्यन्तोट्टगितो इति सूत्रं वर्तते। अतः एतस्य प्रत्ययत्वं न भवति अपितु आगमत्वमेव सिद्ध्यति। टित्करणसामर्थ्यात् भविष्यति इत्युक्तम्। अस्ति अन्य टित्करणस्य प्रयोजनम्। उच्यते इट् इति तत्र टित् स्यात् तर्हि टित्करणस्य केवलम् एतदेव प्रयोजनं नास्ति यत् आद्यन्तोट्टगिति इति टित्वात् आदौ स्यात्। अपरमपि एतस्य प्रयोजनं भवितुमर्हति। किञ्च तत् प्रयोजनं तो अन्यत् अस्ति टित्करणस्य प्रयोजनं। टित् एव इकारो यथा स्यात्। अत्र इकारः यः भवति स टितः एव स्यात् अन्यस्य न स्यात्। अत्र टितः इकारः स्यात् एवं स्यात्। अकारान्त प्रकरणे इकारः न च एषः अकारान्तः। अत्र भवान् कथयति टितः ईकारः यथा स्यात् एतदर्थम् अत्र टित्करणस्य प्रयोजनं भवितुमर्हति। किन्तु ईकारः कुत्र भवति यत्र कश्चन अकारान्तः भवति। तो अकारान्तप्रकरणे ईकारः कथनीयः। अत्र तु वतु प्रत्ययान्तः वर्तते सः अकारान्तः नास्ति न चैषः अकारान्तः। एवमपि कुत एतत् टित्करणसामर्थ्यात् आदिर्भविष्यति। एवमपि कुत एतत् अर्थात् अनेन किम् आयातं यत्र अकारः वर्तते तत्र भविष्यति। टित्करणसामर्थ्यात् सः प्रत्ययः ई प्रत्ययः आदौ स्यात्। तो टित्करणसामर्थ्यात् आदिः भविष्यति। न पुनः अकारान्त प्रकरणे अनकारान्तादपि ईकारः स्यात्। एवं नास्ति अकारान्त प्रकरणे
अनकारान्तादपि ईकारः स्यात्। तत्र अनकारान्त प्रकरणे अनकारान्तादपि ईकारः स्यात् एवं न। अतः तत्र ईकारः न स्यात्, आदौ ईकारः न स्यात् इति कृत्वा अत्र कन् ग्रहणं करणीयम्, तस्मात् कनः ग्रहणं कर्तव्यम् इति भाष्यकारः अत्र पूर्वं स्वकीयं तत्र पूर्वपक्षम् अत्र उपस्थापितवान्। एतद्विषये अत्र भाष्यकारः तत्र कैयटः प्रदीपकारः अत्र कथयति यत् न पुनः कारान्तत् प्रकरणे अनकारान्तादपि ईकारः स्यात् इति कथं स्यात् इति विषये अनकारान्तादिति इत्यत्र यथा डितकरणसामर्थ्यात् भावसंज्ञाभावेपि अत्र टिलोपः भवति, एवमेव टितकरणसामर्थ्यात् अकारान्ताभावेपि अत्र ईकारः स्यात्। आदौ एवं रूपेण एतस्य व्याख्यानं कृतं वर्तते। भाष्यकारः एतस्य विषये सम्यक् समादधाति। सः कथयति न कर्तव्यम्, अर्थात् कन् प्रत्ययस्य अत्र ग्रहणस्य आवश्यकता एव न वर्तते। कथं? प्रकृतम् अनुवर्तते। संख्यायाः अतिशदन्तायाः कन् इति सूत्रे कन् प्रत्ययः कथितः वर्तते, विधीयत्वेन तत्र गृहीतः वर्तते। अतः अत्र तस्मादेव अत्र कन् प्रत्ययस्य अनुवृत्ति स्यात्, सूत्रे कन् प्रत्ययस्य पृथक्तया ग्रहणस्य आवश्यकता नास्ति इति एतस्य तात्पर्यं वर्तते भाष्यग्रन्थस्य। पुनरपि तत्र दृढतया विधानाय भाष्यकारः पृच्छति क्व प्रकृतं। प्रकृतं नाम क्व प्रकरण प्राप्तं वर्तते तत् उच्यते संख्या अतिशदन्ताः कन् इति सूत्रे वर्तते। किन्तु तत्र न भवितव्यम्, यतो हि संख्या अतिशदन्तायाः कन् इति सूत्रे कन् शब्दः यः पठितः प्रत्ययत्वेन सः प्रथमान्तः वर्तते। अत्र वतो ऋड् वा इत्यत्र यः कन् प्रत्ययः स षष्ठ्यन्ततया अङ्गीकृतः स्यात्। वतोः परस्य कनः इडागमो वा स्यात् इति सूत्रस्य तात्पर्यं भवति। तत्र तद्वै प्रथमादिष्टं षष्ठे निर्दिष्टेन च इह अर्थः अत्र प्रथमानिर्दिष्टं वर्तते संख्यातिशदन्तायाः कन् इति सूत्रे। अत्र यस्य कन् प्रत्ययस्य अत्र ग्रहणं करणीयं तत् षष्ठ्यन्तं स्यात्। षष्ठी निर्दिष्टेन च हि अर्थः। वतोः इत्यत्र पंचमी वर्तते था पूर्वमस्माभिः उक्तं, वतोः इत्येषा पंचमी, कन् इति प्रथमायाः षष्ठीं प्रकल्पयिष्यति। तस्मादित्यत्रस्य इति सूत्रेण अतः पूर्वमस्माभिः प्रथमान्तः कन् प्रत्ययः अत्र अंगीक्रियते, अनुवर्त्यते अस्माभिः कन् प्रत्ययः स च प्रथमान्तः। किन्तु वतोः इत्यत्र या पंचमी स प्रथमान्तं कन् प्रत्ययं षष्ठीं प्रकल्पयिष्यति। अतः अत्र अर्थः यः स्यात् तत्र वतोः परस्य कनः इडागमो वा स्यात् इत्यर्थः स्यादेव, न कश्चन दोषः। उच्यते प्रत्यय विधौ पंचमी षष्ठीं प्रकल्पयति। नैषा प्रत्यय विधि, नायं प्रत्यय विधि, विहितः प्रत्ययः प्रकृतश्चानुवर्तते। प्रत्यय विधायकं सूत्रं संख्यातिशदन्तायाः कन् वर्तते, तत्र कन् प्रत्ययत्वेन गृहीतः वर्तते। अतः तत्र तथा विधि भवितुमर्हेत्, अत्र तथा न। अत्र विहितः प्रत्ययः प्रकृतः अनुवर्तते, अतः अत्र कथं स्यात् इति एवं रीत्या अत्र षष्ठी प्रकल्पकत्वम् एतस्य न भवितुमर्हति इति विषये अत्र चिन्तनं वर्तते। अत्र प्रत्यय क्षम्यतां, तत्र
प्रत्यय विधिरयं वर्तते न च प्रत्यय विधौ पंचम्याः तत्र पंचम्याः प्रकल्पिका भवन्ति। अच्छा, अर्थात तत्र प्रत्यय विधि तत्र किमस्ति, तत्र परिभाषा वर्तते यत् प्रत्यय विधौ पंचमी तत्र प्रकल्पिका न भवति। तो अत्र ये एषा कथं प्रकल्पिता भविष्यति? अत्र एवं अत्र प्रश्नः वर्तते। एतद् विषये अत्र विचारः करणीयः। एवं एतद् विषये अत्र भाष्यकारः कथयति प्रत्यय विधिर्न च प्रत्यय विधौ पंचम्याः प्रकल्पिका भवन्ति उच्यते नायं प्रत्यय विधि। अत्र प्रत्यय विधि नास्ति। विहितः प्रत्ययः प्रकृतश्चानुवर्तते। विहितः प्रत्ययः अत्र प्रकृतः अनुवर्तते। अतः अनुवर्तन विषये अत्र प्रत्यय विधान विधिर्नास्ति। फलतः अत्र पंचमी प्रकल्पिका तत्र प्रत्यय विधौ अस्ति। अतः पंचमी यत्र प्रकल्पिका भविष्यति। फलतः अत्र वतोः परस्य कनः ईडागमो वा स्यात् इत्यर्थः स्यादेव कनः ग्रहणस्य पृथक्तया न काचित् आवश्यकता वर्तते। एवं रूपेण अत्र सम्यक्तया प्रतिपादितवान् भाष्यकारः। अत्र विषये तत्र नागेशग्रन्थः कैयटग्रन्थश्चावलोकनीयः। सम्यक् विचारः अत्र वर्तते कैयटस्यापि नागेशस्यापि। कैयटः कथयति प्रकृतश्चानुवर्तते इत्यत्र अत्र प्रकृतश्च इत्यत्र प्रतीकमादाय यत् कथनं वर्तते नायं प्रति विहितः प्रत्ययः प्रकृतश्चानुवर्तते इति प्रकृतः इत्यर्थः। तो अत्र अनुवर्तनं कथं भवति एतद्विषये कथितवान् स्वरितत्व प्रतिज्ञानात् इति भावः। अर्थात् स्वरितत्व प्रतिज्ञा बला स्वरितेनाधिकारः इति सूत्रेण तत्र स्वरितत्व प्रतिज्ञानं भवति। स्वरितत्व प्रतिज्ञानात् तस्य अनुवृत्तिर्जायते उत्तरसूत्रेषु इति अयं विधिः वर्तते। एतद्विषये पुनः अत्र शङ्कते ननु विधानार्थापि कनः अनुवृत्तिः संभवति इटा मा बाधीति। अर्थात अत्र विधानार्थापि कनः अनुवृत्तिः संभवति। अर्थात वतु प्रत्ययान्तात् कन प्रत्ययः भवति तस्य वैकल्पिकः इडागमः भवति इति सूत्रमत्र स्यात्। सूत्रार्थस्य विधानार्थापि कनः अनुवृत्तिः संभवति। इटा मा बाधिति। इटा तत्र इटा बाधनं न भवति। तत्र इट् कनौ वा भवतः पक्षे ठय इति प्रत्यत्रयं स्यात्। अर्थात् इट् भवति कन भवति अथ च पक्षे ठय प्रत्ययः भवति। एवं रूपेण अत्र कश्चन एकः पक्षः कस्यचित् वर्तते। उच्यते नैष दोषः पूर्वसूत्रेण तावत् कन् विहितः तस्य इह अनुवृत्तिर्विधानार्थः न भवति इति प्रतीतिः उपजायते। एवं भूतः तत्र अनुभवः भवति। यतोहि पूर्वसूत्रादेव प्रत्ययः भवति। अनेन सूत्रेण तस्य विधानस्य आवश्यकता एव नास्ति। तत्र किम अनिष्ट प्रकल्पनया अनेक बाधः अस्तु एवं क्षमतां तस्य इहानुवृत्ति विधानार्थः न भवति इति प्रतीतिः उपजायते। तस्मात् द्वितीयतरस्य इत्यस्य च परिभाषा अवतिष्ठते।
तेन अत्र या पंचमी विभक्ति सा प्रथमां विभक्तिं तत्र षष्ठीत्वेन प्रकल्पयिष्यति। अतः अत्र वतोः परस्य कनः ईडागमो वा स्यात् इत्यर्थः निष्पद्यते। तत्र किम अनिष्ट प्रकल्पनया अनेक बाधा अस्तु अथ इष्ट प्रकल्पनया सर्वानुग्रह तत्र सर्वानुग्रह न्याय लक्ष्यस्य तथावस्थानाच्च इत्येवं रूपेण कैयटः कथितवान्। तस्य तात्पर्यं वदति तावतिकः तावत्कः इत्येमेव अवस्थानात् अर्थात् एतदेव रूपं भवति अनयोः तावत् यावत् शब्दयोः एवं च लक्ष्यानुसारी व्याख्यानमेव अत्र करणीयम् इति एवं रूपेण कैयटः अत्र कथितवान्। नागेशभट्टोपि तस्य कैयटकथनस्य अनुमोदनं कृतवान्। तीर्थं वतो ऋड्वा इति सूत्रस्य व्याख्यानं भाष्यकारेण अत्र सम्यक्तया प्रतिपादितं वर्तते। अग्रे सूत्रं वर्तते 20-30भ्यां ढ्वुनसंज्ञायाम्। एतस्य सूत्रस्य अर्थं वदति तावत् काशिकाकारः स कथयति यः 20 शब्दः वर्तते 30 शब्दः वर्तते एताभ्यां 20-30भ्यां शब्दाभ्यां ढ्वुन प्रत्ययः भवति किन्तु संज्ञा विषये न भवति असंज्ञायां वर्त विषये भवति। कस्मिन् अर्थे ढ्वुन प्रत्ययः भवति आर्ह्येषु अर्थेषु आर्हि अर्थेषु अत्र भवति। तो 20 प्रमाणम् अस्य परिमाणम् अस्य इति 20कः 30 परिमाणम् अस्य इति 30कः अत्र 20 शब्दात् 30 शब्दात् अत्र ढ्वुन प्रत्ययः भवति। अत्र 20 इति सूत्रेण 20 शब्दात् अत्र ति इत्यस्य लोपः भवति 30 इत्यत्र टेर् लोपः भवति। एवं रूपेण 20कः 30कः इति प्रयोगौ संभव तत्र भवतः। अतः 20कः 30कः इति संज्ञा विषये तेषां प्रयोगः न भवति। यदा संज्ञा विषयः कश्चन भवति तदा तत्र कन् प्रत्ययः एव भवति। अतएव असंज्ञायाम् इति किं 20कः 30कः एवं अत्र प्रयोगः अत्र जायते। प्रश्नः भवति अत्र कथं पुनः अत्र कन् यावता अतिशदन्ताय कन् इति परिदासेन भवितव्यम्। अत्र कन् कथं पुनः अत्र कन् प्रत्ययः कथं स्यात् 30कः इत्यत्र। यतोहि अत्र तु अतिशदन्तायाः कन् इति सूत्रेण अतिशदन्तायाः इत्यस्य परियुदा अत्र निषेधः वर्तते। अतः अत्र 30कः इत्यत्र 20कः इत्यत्र कन् प्रत्ययः कथं स्यात्। भवान् तु असंज्ञायाम् इति किं 20कः 30कः इति एवं रूपं तत्र उदाहरणं प्रस्तुतवान्। किन्तु अतिशदन्तायाः अत्र अत्यन्ताः या संख्यावाचकः शब्दः शदन्तः या संख्यावाचकः शब्दः तस्मात् कनु प्रत्ययः न भवतु इति तत्र पूर्वसूत्रे प्रतिपादितं। कथम् अत्र 20कः 30कः इति एवं रूपेण कश्चन अत्र जिज्ञासा विशेषः अत्र समागतः। तदा उच्यते योग विभागः करिष्यते। अत्र योग विभागः भवति। कथं योग विभागः भवति 20-30भ्यां कन् प्रत्ययः भवति तथा ढ्वुन संज्ञायाम् अर्थात् 20-30भ्याम् इति एकः योगः ढ्वुन संज्ञायाम् इति द्वितीयः योगः। 20-30भ्याम् इति यः प्रथमः योगः तत्र कन् प्रत्ययस्य अनुवृत्तिर्भवति। संख्यायाः अतिशदन्तायाः कन् इति सूत्रेण कन् इति प्रत्ययः अनुवर्तते। तेन क्वचित् त्यन्तस्य 30 इत्यत्यन्तस्य शदन्तस्य च संख्यावाचकस्य शब्दस्य या तत्र त्यन्तात् शदन्तात् संख्यावाचकः शब्दात् क्वचित् कन् प्रत्ययः विधीयते इष्टस्थले तेन 20-30भ्याम् इति कन् प्रत्ययः भवति। अनन्तरं ढ्वुन संज्ञायाम् अर्थात असंज्ञा विषये ढ्वुन प्रत्ययः भवति। तेन 20कः 30कः इति रूपं सिद्ध्यति। एवं रूपेण काशिकाकारः एतस्य सूत्रस्य व्याख्यानं कृतवान्। भाष्यकारः अत्र
कीदृशं व्याख्यानं करोति पश्यामस्तावद्वयम्। भाष्यकारः कथयति अत्र पूर्वं प्रश्नः एव भवति असंज्ञायाम् एतत् सूत्रं 20 शब्दात् 30 शब्दात् धुन प्रत्ययं विदधाति आर्ह्येषु अर्थेषु। तर्हि संज्ञा विषये 20 शब्दस्य 30 शब्दस्य प्रत्यय विधाने तस्मिन्नेव अर्थे कथं भूतं स्वरूपं भवति, कथम् अत्र प्रयोगः सिद्ध्यति इति प्रश्नः जागर्ति। किमर्थम् असंज्ञायां किमर्थं त्रिंशकः त्रिंशत्कः विंशतिकः इति प्रयोगः कथं भवति, कथं चात्र कन् प्रत्ययः भवति? प्रश्न उत्तरं भवति संख्यायाः कन् संख्यावाचकात् तत्र 20 शब्दात् 30 शब्दात् तत्र कन् प्रत्ययः। तदा उच्यते संख्या अतिशदन्तायाः इत्यत्र अत्यन्ताया शदन्ता वा या संख्यावाचकः शब्दः तस्मात् तत्र कन् प्रत्ययः न भवति, प्रतिषेधः स्यात् अतिशदन्तायाः कन् इत्यस्य। तदा उच्यते एवं तर्हि आचार्य प्रवृत्तिर्ज्ञापयति भवति अत्र कन् इति, अत्र कन् प्रत्ययः भवति। कथं भवति कन् प्रत्ययः? यदयं 20कात् खः इति प्रत्ययान्त निपातनं करोति। 20कात् खः इत्यत्र प्रत्ययान्तात् अत्र क प्रत्ययान्तात् अत्र ख प्रत्ययस्य यद् विधानम् अत्र भवति तत्र सूत्रकारः 20कात् ख इति सूत्रे 20को इति शब्दस्य पाठं स्वीकृतवान्। तेन ज्ञायते क्वचित् 20 शब्दात् 30 शब्दात् कन् प्रत्ययः भवति। अतः अत्र 20कात् ख इत्यत्र क प्रत्ययान्त निपातनस्य सूचनात् एवं भवति। 20 एतद् ज्ञापकं स्यात्। अत्र उच्यते 20कात् ख इत्यत्र यः अत्र 20 शब्दात् क प्रत्ययः स क प्रत्ययः अत्र कल्पितस्य एतद् विषये यत् अत्र 20 शब्दात् तत्र कन् प्रत्ययः भवति। भवत्यत्र कन् इति यदयं 20कात् ख इति प्रत्ययान्तं निपातनं करोति। कः करोति? सूत्रकारः करोति। 20 एतद् ज्ञापकं स्यात् उच्यते नेत्या, अर्थात अत्र ज्ञापकं न स्यात्। योगापेक्षं ज्ञापकम्, योगापेक्षम् अत्र ज्ञापकं न भवति। अथवा योग विभाग कर्षत्र योग विभाग भवति। 20-30भ्यां कन् इति एकः योगः, द्वोन संज्ञायाम् इति द्वितीयः योगः। एवं तत्र योगद्वयं करणीयम्। तदा एवं रूपेण अत्र योग विभागम स्वीकृत्य भाष्यकारः अत्र 20कः 30कः इति प्रयोगद्वयं स्वीकृतवान्। यस्य विषये सम्यक्तया काशिकाकारेण प्रतिपादितम् आसीत्। अत्र प्रत्ययान्त निपातन इति विषये अत्र कैयटः सम्यक् विचारयति। कन् प्रत्ययान्तोच्चारणमित्यर्थः। कन् प्रत्ययान्त निपातनं नाम कन् प्रत्ययान्तोच्चारणमित्यर्थः। ननु 20 शब्दे शति च प्रत्ययात्वात् शब्दस्य अनर्थक्यात् प्रतिषेध प्रसंगाभावात् किं ज्ञापकाश्रयणेन इति यद् भगवता यदा उक्तं तस्य विषये उच्यते। अत्र यत् द्विदश शब्दश्च विंशादेशः ति प्रत्ययः इत्येषा प्रक्रिया आश्रियते। अर्थात् द्विदश इति शब्दः, द्विदश शब्दस्य विंशादेशः, विंश इति आदेशः भवति। तदनन्तरं
यदा विंश इति आदेशः भवति तत्र ति प्रत्ययः भवति, तदा विंशति शब्दः सिद्ध्यति। तो एवं रूपेण एतस्य विचारः अत्र कृतः वर्तते। एवं हि ज्ञापकाश्रयेण त्रिंशत् क शब्दोऽपि सिद्ध्यति, अन्यथा त्रिंशत् शब्दः शतः अवधारणात् तत्र कैयटः प्रतिपादयति, अत्र त्रिंशत् शब्दोऽपि सिद्ध्यति, अन्यथा त्रिंशत् शब्दे शतः अर्थवत्वाभावात् अत्र तादृशं रूपं कथमपि न सिद्ध्यति। तो एवं अग्रे तावत् पुनः कैयटः वदति, ननु विंशति शब्दात् अज्ञाताद्यर्थ विवक्षायां कन् प्रत्यय विंशति का शब्द स्यात् इति कथं ज्ञापकम् उच्यते। नैतद् स्वार्थके कन् प्रत्यय विंशतिकायाः इति निर्देशः स्यात्। असंज्ञायां डूनः विधानात् संज्ञा विषयमेव ज्ञापकस्य आश्रयणीय, अतः संज्ञापक्षे एतत् कार्यं भवति। अग्रे तत्र योगापेक्षम् इति पदमागतं भाष्ये। अत्र योगापेक्षम् नेत्यः योगापेक्षं ज्ञापकम्। यथा पुंवत् इत्यत्र योगापेक्षत्वात् ज्ञापकस्य वत्यर्थे नयस्नयोः अप्रवृत्तौ नय विषयत्वं न भवति, एवमेव अत्रापि ज्ञातव्यं वर्तते। एवं व्याख्यानम् एतस्य कैयटः कृतवान्। नागेशभट्टोऽपि तथैव कैयट कथनमेव अङ्गीकृतवान्, भिन्नतया किमपि नोक्तवान्। अग्रे सूत्रं वर्तते कंसाट्टिठन्। कंसाट्टिठन् इति सूत्रविषये अत्र प्रतिपादयति काशिकाकारः, कंस शब्दात् टिठन् प्रत्ययः भवति आर्हेषु अरस्थेषु। अयं टिठन् प्रत्ययः ठञ् प्रत्ययस्य अपवादः। अत्र यः टिठन् इत्यत्र टकारः वर्तते सः वस्तुतः गीप विधानार्थः वर्तते। एवमेव अत्र यः टिठन् प्रत्ययः अत्र भवति अर्हिष्टे सः ठञ् प्रत्ययस्य बाधः। अत्र टकारः गीप अर्थः वर्तते, इकारः उच्चारणार्थः वर्तते, नकारः अत्र टिठन् इत्यत्र नकारः स्वरार्थः वर्तते। अवशिष्टभागः अत्र यः ठो इति तस्य स्थाने अत्र इक आदेशे सति अत्र कंसिकः कंसकी इति रूपेण। तो एवं अत्र कार्यं जायते। अग्रे तावत् अत्रैव वार्तिकत्रयम् अत्र वर्तते। प्रथमं वार्तिकम् अर्धाच्चेति वक्तव्यम्, अर्थात् अधशब्दादपि टिठन् प्रत्ययः भवति। अनन्तरं कर्षापणात् टिठन् वक्तव्यः, कर्षापण शब्दादपि टिठन् प्रत्ययः भवति। एवं प्रतिशब्दश्च अस्य आदेशो वक्तव्यः, प्रतीति आदेशो भवति। प्रतीका एवं अत्र ये तत्र प्रयोगाः अत्र कथिताः। कंसप्साट् टिठन् प्रत्यय कंसिकः कंसिकी। एवं अत्र एवं अत्र कार्यं प्रवर्तते। तो कर्षापणात् टिठन् इति कार्षापणिकः कार्षापणिकी। प्रतिशब्दात् टिठन् प्रत्यय प्रतीकः प्रतीकी इति एवं रूपं भवति। तो एवं रीत्या एतस्य सूत्रस्य व्याख्यानम् अत्र सञ्जातं वर्तते। भाष्यकारः एतद्विषये किं प्रतिपादयति तावत् विचारयामः। भाष्यकारः कथयति यत् टिठन् नर्धाच्च, अर्थात् टिठिन् प्रत्ययः यथा कंस शब्दात् भवति तथा अर्थ शब्दादपि भवति। टिठन् अर्धाच्चेति वक्तव्यं, तेन अर्धिकः अर्धिकी इत्यपि रूपं जायते। अनन्तरं द्वितीयं वार्तिकं वर्तते कार्षापणाद् वा प्रतिश्च। कार्षापण शब्दात् टिठन् प्रत्ययः भवति, एवं प्रतिशब्दादपि टिठन् प्रत्ययः भवति।
इत्थम् अत्र चिन्तनम् अत्र अग्रे भाष्यकारः अत्र कथयति कार्षापणाद् वा टिठन् वक्तव्यः वाच प्रतिरादेशः एवं अत्र कृतवान् अर्थात् कार्षापण शब्दस्य टिठन् प्रत्ययः वैकल्पिकः भवति प्रकृतेश्च वैकल्पिकः प्रतिः इति आदेशः भवति तेन यदा केवलं अत्र किं भवति अत्र कार्षापणम् अर्हति कार्षापणिकः कार्षापणिकी अत्र कार्षापण शब्दस्य कन् प्रत्यय अत्र क्षम्यताम् अत्र टिठन् प्रत्यये परे अत्र प्रति इति आदेशः भवति विकल्पेन यदा प्रति आदेशः तदा प्रतीकः प्रतीकी इति भवति एवं एतस्य व्याख्या सूत्रस्य व्याख्यानं सम्यक्तया का भगवता भाष्यकारेण अत्र कृतः वर्तते अत्रैव विरम्यते यतोहि सूत्रम् अग्रिमसूत्रं यद् वर्तते तत् अधिकं समयम् अपेक्षते इति कृत्वा अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।